ॐ oh, शुक्लाम्बरधरं विष्णुं शशिवरलं चतुर्भुजं प्रसन्नवदनं जाये सर्वविघ्नोपशान्तये अगजानन पद्माक्षं गजाननमहर्षिषम् अनेकदन्त शुभो गुरुदेवो महेश्वर गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः ॐ श्रीसद्गुरुप्रार्थना हो परं जैश्वरूपं तुर्यं त्रैगुण्यतीर्थनीलं कलयते मानसतेजासिन्दूरमूर्तिं योगेन्द्रा ब्रह्मरेन्द्रे सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं गङ्गं गणेशं ज्ञापकं चिन्तयन्ते ॐ गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः ॐ मखण्डमण्डलाकारं व्याप्तं येन चराचरम् तत्पदं दर्शनं योगं तस्मै श्रीगुरवे नमः ॐ गुरुवे सर्वलोकानां विषदेवविरोगिणम् हृदये सर्वविद्यानां दक्षिणमूर्तये नमः ॐ मन्नादो श्रीजगन्नादो मद्गुरुं श्रीजगद्गुरुं ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः ॐ मन्तर्ज्योतिबर्हिर्ज्योतिपत्तिर्ज्योतिपरपरा ज्योतिर्ज्योतिस्वयं ज्योतिहात्मज्योतिशिवोऽस्महम् ीराम राम रामे तीरमे रामे मनोरमे रामनाम वरानने ॐ सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपते ब्रह्म शिवो मे स्तु सदाशिवम् ॐ प्रथमं तारकं चैव तृतीयं दण्डमुच्यते प्रियं कुण्डलाकारं चतुर्भं चक्रचन्द्रकं पञ्चमं बिन्दुसंयुक्तं योमितिज्योतिरूपकं मनोजपं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतं वसिष्ठं वातात्मजं वानरयोगमुख्यं श्रीरामदूतं शिरसा नमामि ॐ दीप्रह्लाद नारद पराशरपुण्डरीका व्यासाम्बरीषा सुखा सौज्ञका भीष्मदालियं रुक्माणगर्जन वसिष्ठा ब्रविब्रिभीषण पुण्यनिमान् परमभागवता स्वरा मे ॐ गङ्गे चेयमुना चैवा चे सरस्वती नर्मदा सिन्धुकावेरी जलोऽस्मिन् सन्निधिं गुरुं ओमकालमुद्यहरणं सर्वव्याधिनिवारणं सकलपापत्यहरणं श्रीविष्णुपादोदकं पावनं शुभम् ॐ श्रीसद्गुरुप्रार्थनासम्पूर्णम् मङ्गलं गुरुदेवाय महनीय गुणात्मने सर्वलोकशरण्याय साधुरूपाय मङ्गलम्